श्री गुरुभ्यो नमः। तृतीयाध्याये किंचित् कर्तव्यः विचारः उपस्थापनीयः अस्ति। प्राधान्येन सारम् उपस्थापयामि, तत्तत् श्लोकं स्वीकृत्य तदानीं कर्तव्यः विचारोऽपि उपस्थाप्यते तत्तत् प्रसंगे। तृतीयाध्याये आहत्य 43 श्लोकाः वर्तन्ते। तत्र प्रथमश्लोकद्वयं तु अर्जुनस्य प्रश्नात्मकम् एव वर्तते, प्रश्नात्मकः श्लोकः वर्तते। तत्र अर्जुन उवाच इत्यारभ्य जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। अनन्तरं व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयामित्येवं प्रथमश्लोकं तु प्रश्नरूपः श्लोकः। अनन्तरं तृतीयश्लोकादारभ्य भगवतः प्रतिवचनं वर्तते। तत्रापि तृतीयश्लोके आदौ तु उक्तयोः निष्ठयोः पुनः उपदेशः कृतः केवलं तृतीये श्लोके। अनन्तरं न कर्मणां समारम्भात् इति चतुर्थश्लोकादारभ्य एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति इति षोडशश्लोकपर्यन्तं कर्मणि अधिकृतस्य अनात्मज्ञस्य कर्मनिष्ठा उक्ता। एतावत्पर्यन्तं षोडशश्लोकपर्यन्तं। तत्र च कर्मानुष्ठाने अनेके हेतवः उक्ताः, अकरणे च दोषाः अपि उक्ताः। तत्र भाष्यकाराणाम् एवं वाक्यं वर्तते। एवं भाष्यकारैः अत्र लिखितं षोडशश्लोकस्य व्याख्यानावसरे, तस्मात् अज्ञेन अधिकृतेन कर्तव्यमेव कर्म इति प्रकरणार्थः। प्राक् आत्मज्ञाननिष्ठा योग्यता प्राप्तेः तादर्थ्येन कर्मयोगानुष्ठानम् अधिकृतेन अनात्मज्ञेन कर्तव्यम् इत्येतत् न कर्मणाम् अनारम्भात् इत्यत आरभ्य शरीरयात्रापि च तेन प्रसध्येद कर्मणः इत्येवमन्तेन प्रतिपाद्य यज्ञार्थात् कर्मणोऽन्यत्र इत्यादिना मोघं पार्थ स जीवति इत्येवमन्तेनापि ग्रन्थेन प्रासङ्गिकम् अधिकृतस्य अनात्मविदः कर्मानुष्ठाने बहुकारणम् उक्तम् तदकरणे च दोषसङ्कीर्तनं कृतम् इति भाष्यम्। तर्हि इदानीं किञ्चित् विमृश्यते तत्र किं किं कारणं भाष्यकारैः उक्तम् एकैकस्मिन् श्लोके, अकरणे च कः दोषः उक्तः इत्येतत् किञ्चित् विमृश्यते चतुर्थश्लोकात् आरभ्य षोडशश्लोकपर्यन्तम्। एवं वर्तते। चतुर्थश्लोकः अस्ति, न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति इति वर्तते। अस्मिन् श्लोके भगवता कर्मयोगस्य ज्ञानयोगस्य च परस्परं कार्यकारणभावः एव उक्तः इत्येव वक्तव्यं, तथैव व्याख्यातं च भाष्यकारैः। एवं भाष्यं वर्तते, नैष्कर्म्यं निष्कर्मभावं कर्मशून्यतां ज्ञानयोगेन निष्ठां निष्क्रियात्मस्वरूपेण अवस्थानमिति यावत् इति नैष्कर्म्यम् इति पदार्थः विवृतः। तत्रैव अनन्तरं भाष्यकारैः उक्तं कर्मणाम् अनारम्भात् नैष्कर्म्यं न अश्नुते इति वचनात् तद्विपर्ययात् तेषाम् आरम्भात् नैष्कर्म्यम् अश्नुते इति गम्यते। तर्हि कस्मात् पुनः कारणात् कर्मणाम् अनारम्भात् नैष्कर्म्यं नाश्नुते, अवश्यम् अश्नुते एव। अतः अनेन किं प्रतिपाद्यते, कर्मयोगः ज्ञानयोगं प्रति कारणं, तस्मात् त्वं कर्मयोगं कुरु इति एकं कारणं। तर्हि कर्मयोगज्ञानयोः कार्यकारणभावोऽस्ति इति कृत्वा त्वं कर्मयोगं कुरु, योगबुद्ध्या कर्मानुष्ठानं कुरु इति एकं कारणम् अस्मिन् श्लोके उक्तमस्ति। द्वितीयः अग्रिमश्लोकः वर्तते, न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः इति वर्तते। अत्र तु कः हेतुः उक्तः, कश्चन यदि संसारी वर्तते सः अवश्यं गुणैः विचाल्यते एव, सत्वरजस्तमो गुणैः सर्वोऽपि सर्वदा विचाल्यते एव। तर्हि कर्म अकृत्वा तु न कश्चन स्थातुमर्हति, तर्हि त्वयापि अन्ततो गत्वा कर्म कर्तव्यमेव अस्ति। तथा च एवं स्थिते तर्हि धर्मानुष्ठानमेव कर्तुं युक्तं। तर्हि अवश्यं सर्वोऽपि जनः अवश्यं गुणैः विचाल्यते एव, कर्म च किञ्चित् कर्तव्यमेव।
तत्रापि उदासीनं कर्म तु किञ्चित् लौकिकं स्थित्यर्थं कर्तव्यमेव, तत्र तु संशयः एव नास्ति। तर्हि अवश्यमपि धर्मोऽपि यदि अनुष्ठीयते तर्हि अवश्यं तत्र श्रेयोऽपि भविष्यति। तदपि योगबुद्ध्या अनुष्ठीयते चेत् पुनः पूर्वोक्तरीत्या ज्ञानयोगं प्रत्यपि साधनं भवति खलु। एतावत् अर्थः वक्तव्यः। तथा च गुणैः विचाल्यमानत्वात् त्वया पुनः अवश्यं कर्मयोगः कर्तव्य एव इति पर्यवसानमस्ति। अनन्तरश्लोकः वर्तते, कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते इति। कश्चन कर्मेन्द्रिय इत्युक्ते कर्मेन्द्रियाणि न प्रवर्तते इत्युक्ते प्रकृते इदानीं लौकिककर्मविषये तु प्रकृते न वक्तव्यं, प्रसङ्गो नास्ति। धर्मविषये एव इदानीं प्रसङ्गः वर्तते। तथा च यः कर्मेन्द्रियाणां धर्मे व्यापारं न करोति इत्युक्ते धर्मानुष्ठानं न करोति इत्यर्थः। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन्, सः धर्मानुष्ठानं तु न करोति। यः इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। परन्तु सः तु विषयान् सर्वान् अपि उपभुङ्क्ते इत्युक्ते विरक्त इव इति आचरति, कर्म च न करोति इति। तादृशः कश्चन वैराग्यमपि न जातं, कर्म च न करोति, तर्हि तादृशस्य का स्थितिः इत्युक्ते अवश्यं प्रत्यवायः स्यात् इत्येव तात्पर्यम्। यतोहि मिथ्याचारः इति पदस्य भाष्यकारैः पापाचारः इति व्याख्यानं कृतमस्ति। तथा च विहितकर्म न अनुष्ठीयते चेत् पापं भविष्यति इति कृत्वा विहितकर्माननुष्ठानस्य पापजनकत्वादपि त्वया तु अवश्यं कर्म कर्तव्यमेव अस्ति। तदेव कर्म तर्हि योगबुद्ध्या कुरु, तदानीं तत् ज्ञानयोगस्यापि साधनं भविष्यति इति तात्पर्यं। तथा च अवश्यं योगः कर्तव्यः इति। अत्र इदमपि वक्तुं शक्यते, अत्र कर्मयोगे प्रवर्तनीयः अस्ति, तर्हि अकरणे प्रत्यवायजनकत्वं तु कर्मयोगस्य तु नास्ति, किन्तु कर्मणामेव खलु वर्तते। यतोहि कर्मयोगं करोति चेत् कर्मयोगस्तु न नित्यं कर्म एव, इत्युक्ते नित्यं कर्म तु नास्ति। इत्युक्ते कर्मयोगस्य अकरणे प्रत्यवायः इति तु नास्ति। तर्हि प्रकृते कर्मणामेव खलु प्रकृते अकरणे प्रत्यवायजनकत्वम् अस्ति। इदानीम् अत्र तु पाप अजनकत्वं कस्य वक्तव्यम् इत्युक्ते कर्मणां खलु वक्तुं युक्तं, न तु कर्मयोगस्य। प्रकृते च अर्जुने कुत्र प्रवर्तयितुम् इष्टः इत्युक्ते इदानीं कर्मयोगे चेत् कर्मानुष्ठानस्य तत् किमर्थम् इदानीं प्रसङ्गः इत्युक्ते योगबुद्धिरपि कुत्र उपदेष्टुं शक्यते। यस्य कर्मानुष्ठानं प्रसक्तं तत्रैव खलु योगबुद्धिः उपदेष्टव्या। तर्हि कर्मणि प्रवृत्तिं सम्पाद्यैव तत्र योगबुद्धिरपि कर्तव्या अस्ति इति स्थितिः वर्तते। प्रकृते अर्जुनस्य तु धर्मानुष्ठानमेव न प्रसक्तं, तर्हि धर्मानुष्ठानस्यापि अकरणे प्रत्यवायजनकत्वम् अस्मिन् सन्दर्भे बोधयितुं युक्तं। यद्यपि कर्मयोगाध्यायः, तथापि योगबुद्धिं विनापि यत् कर्म क्रियते तदकरणेपि प्रत्यवायजनकत्वम् अस्मिन् प्रकरणे प्रतिपादयितुं युक्तमेव इति कृत्वा तदुत्तरमेव योगबुद्धेः उपदेशः कर्तुं शक्यते इति कृत्वा अतः अयम् उपदेशोऽपि अस्मिन् प्रकरणे सार्थकः इति एवं सङ्गतिः योजनीया अस्ति। अयं षष्ठश्लोकः। तदुत्तरं यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते। तर्हि इदानीं स्तुतिः क्रियते इत्येव वक्तव्यं। यः एवं न करोति, किन्तु यः सङ्गं विना इन्द्रियाणि मनसा नियम्य तत्तत्कर्मणः यत् फलं तद् अननुसन्धाय तत्र इच्छां विना यः कर्मेन्द्रियैः कर्मयोगं यः करोति असक्तः सन् तत्तत्कर्मणः यत् फलं तत्र सङ्गं विना तत्र इच्छां विना यः करोति स तु विशिष्यते इति। यः विहितकर्मानुष्ठानं योगबुद्ध्या यः करोति तस्य स्तुतिः क्रियते। तेन च अत्र तु पापजनकत्वं नास्ति इत्यपि बोध्यते। तदपि बोधनीयं। यतोहि प्रकृते अर्जुनः किं मन्यते, युद्धं यत् कर्म क्षात्रं तत् प्रकृते पापजनकम् इति खलु। तर्हि पूर्वोक्तः यः असाधारणभ्रमः अर्जुनस्य वर्तते, तर्हि तदपि उपदेष्टव्यमेव अस्ति इति कृत्वा अयम् उपदेशः अत्र सार्थकः इति कृत्वा क्षात्रं कर्म तद् योगबुद्ध्या क्रियमाणं क्षात्रं कर्मेति कृत्वा धर्मत्वादेव तत् पापजनकं न भविष्यति। योगबुद्ध्यापि करोतु तत् इतोपि विशिष्टं भविष्यति। यतोहि पूर्वोक्तकार्यकारणभावः उक्तः खलु। ज्ञानयोगं प्रति कर्मयोगस्य साधनत्वमपि वर्तते, अतः विशिष्यते, विशेषो वर्तते, अतः अवश्यं त्वया कर्मयोगः कर्तव्यः इति इदमपि अन्यत् कारणम् अनेन श्लोकेन उच्यते। अनन्तरं नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्ध्येद् अकर्मणः इति वर्तते। अत्र नियतं कुरु कर्मत्वम् इत्यस्य नित्यकर्म इत्येव अर्थो व्याख्यातः। भाष्यम् एवं वर्तते, यः यस्मिन् कर्मणि अधिकृतः फलाय च अश्रुतं तन्नियतं कर्म। तर्हि नित्यं शास्त्रोपदिष्टं कर्म इत्यर्थः आयाति। नित्यकर्म अनुष्ठाने सति पुनः प्रत्यवायः स्यादेव।
तर्हि पुनः अन्ततो गत्वा अभावात् भावोत्पत्तिर्नास्ति पापं सूचयति इत्यादि कल्पनापर्यन्तं गन्तव्यमेव अस्ति। सामान्यतः करणे प्रत्यवायः इत्यपि उच्यते। तथा च सति अवश्यं एवमेव नित्यं कर्म नित्यकर्मणां पापक्षयं प्रति जनकत्वमपि अस्ति एव। तर्हि अक्रियमाणं सत् पापक्षयश्च न भवति, तथा च कार्यान्तरे प्रतिबन्धकमपि भवति इति कृत्वा शरीरयात्रापि न प्रसिद्ध्येत्। अतः अवश्यं त्वया शरीरस्थित्यर्थं शरीरयात्रा निर्वहणार्थमपि त्वया अवश्यं कर्म कर्तव्यमेव अस्ति इति आशयः। इति अष्टमश्लोके अपरः एकः हेतुः भगवता उपदिष्टः। तदुत्तरं यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर इति श्लोकः। अत्र कर्मणां बन्धकत्वं नास्ति इति उच्यते। केषां कर्मणाम् इत्युक्ते योगबुद्ध्या अनुष्ठीयमानानां कर्मणां बन्धकत्वं नास्ति इति उच्यते। अत्र यज्ञार्थात् कर्मणोऽन्यत्र यज्ञः इति शब्दस्य विष्णुः इत्यर्थः व्याख्यातः, यज्ञो वै विष्णुः इति। तर्हि यज्ञार्थं कर्म इत्युक्ते ईश्वरार्पणबुद्ध्या क्रियमाणं कर्म। अत्र भाष्यवाक्यमपि यज्ञो वै विष्णुः इति श्रुतेः यज्ञः ईश्वरः तदर्थं यत् क्रियते तत् यज्ञार्थं कर्म इति भाष्ये व्याख्यातमस्ति। तथा च तद्भिन्नं यत् कर्म इत्युक्ते ईश्वरार्पणबुद्ध्या क्रियमाणं यत् कर्म तद्भिन्नं यत् कर्म तत्सर्वमपि कीदृशं तद्बन्धकं योगबुद्ध्या क्रियमाणम् ईश्वरार्पणबुद्ध्या क्रियमाणम् इदमेव कर्म बन्धकं न भवति इति उच्यते। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। अतः सङ्गं विना इदं कर्म कुरु इति। अत्रापि इदं चिन्तयितुं शक्यते तत्कथं ईश्वरार्पणबुद्धिं विनापि विहितं नित्यं कर्म क्रियते चेत् तत्कथं बन्धकं स्यात्, निषिद्धं कर्म क्रियते चेत् तद् बन्धकं स्यात्। तर्हि एतादृशं विहितमपि काम्यं नित्यं च क्रियते चेत् तत्कथं बन्धकं स्यात् इत्युक्ते अध्यात्मशास्त्रे पुण्यजनकमपि कर्म यदि क्रियते तर्हि तस्य संसार आपादकत्वात् पुण्यजनकस्यापि कर्मणः बन्धकत्वम् इष्टमेव अस्ति इति कृत्वा तादृशानां कर्मणामपि बन्धकत्वम् इष्टं। तर्हि योगबुद्ध्या क्रियमाणं तु बन्धकं न भवति इति। यतोहि इदानीम् अत्र संयोगपृथक्त्वन्यायेनैव अत्र एतेषां नित्यकर्मणां चित्तशुद्धिफलकत्वम् उच्यते। तथा च तदेव कर्म यदा इदमेव नित्यकर्म यदा चित्तशुद्धिरूपसङ्कल्पेन चित्तशुद्धिर्मे भवतु इति सङ्कल्पेन क्रियमाणं यत् कर्म तत्कर्म तु चित्तशुद्ध्य उपैकं पुण्यमेव जनयिष्यति, फलान्तरं तु न जनयति इति कृत्वा तस्य बन्धकत्वं तु नास्ति इति एवं व्याख्यातुं शक्यते इति भाति। अतः चित्तशुद्धिर्मे भवतु इति बुद्ध्या ईश्वरार्पणबुद्ध्या च क्रियमाणं यत् कर्म तादृशानां कर्मणां तु बन्धकत्वं नास्ति इति एवं व्याख्यातव्यम्। अनन्तरम् इति नवमश्लोके स्थितिः। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वमेषवोस्त्विष्टकामधुक् इति वर्तते। अनेन श्लोकेनापि इष्टकामधुक्त्वम् इत्युक्ते अभिप्रेतफलविशेषजनकत्वं विहितकर्मानुष्ठानस्य उच्यते। अत्र तु दशमे श्लोके कर्मयोगस्य योगबुद्ध्या क्रियमाणस्य कर्मणः विषये न प्रतिपाद्यते, किन्तु केवलस्य कर्मणः। यतोहि सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वमेषवोस्त्विष्टकामधुक् इत्युक्ते सामान्यतः इदानीम् अर्जुनस्य इदानीं स्वधर्मे एव प्रवृत्तिः निरुद्धा वर्तते, तर्हि तत्रैव प्रवृत्तिः सम्पादनीया अस्ति। तदुत्तरं खलु तत्र योगबुद्ध्या तत्र अर्जुनः प्रवर्तेत। तर्हि तस्यैव प्रसक्तिं सम्पादयितुम् अत्र विहितकर्मानुष्ठानमेव यस्य अर्जुनस्य न प्रसक्तं तस्य तत्र प्रवृत्तिरुपपादनीया इति कृत्वा फलविशेषजनकत्वं प्रकृते अस्मिन् श्लोके प्रतिपाद्यते। इति कृत्वा कर्मयोगाध्याये इदं कर्मणि अपि प्रवृत्तिः युज्यते, न केवलं योगबुद्ध्या क्रियमाणे कर्मणि प्रवृत्तिः अपेक्षिता अर्जुनस्य, केवलकर्मण्यपि प्रवृत्तिः अपेक्षिता। तदर्थम् अयम् उपदेशः इति वक्तुं शक्यते। भाष्येपि तत्र योगबुद्ध्या क्रियमाणे कर्मणि प्रवृत्तिः इत्येतत् सूचकं किमपि नास्ति भाष्येपि। दशमश्लोकस्य एवमेव व्याख्यानमस्ति। इतश्च अधिकृतेन कर्मेण कर्तव्यं सहेति सह यज्ञाः यज्ञसहिताः प्रजाः त्रयो वर्णाः ताः सृष्ट्वा उत्पाद्य पुरा पूर्वं सर्गादौ उवाच उक्तवान् प्रजापतिः प्रजानां सृष्टा अनेन यज्ञेन प्रसविष्यध्वं प्रसवः वृद्धि उत्पत्तिः तां कुरुध्वम् एषः यज्ञो वै युष्माकम् अस्तु भवतु इष्टकामधुक् इष्टान् अभिप्रेतान् कामान् फलविशेषान् दोग्धि इति इष्टकामधुक्। तर्हि योगबुद्ध्या क्रियमाणस्य कर्मणः विषये किमपि नोच्यते। तथा च स्वकर्मणि नित्यकर्मणि इदानीं प्रवर्तयति भगवान् अनेन श्लोकेन इत्येव भाति, तदपि युज्यते एव। अनन्तरम् इष्टान् भोगान् हि वो देवा दास्यन्ते ततः प्राक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इति वर्तते। तत्रापि विहितकर्मानुष्ठानस्य देवताप्रसादद्वारा
मोक्षस्वर्ग अन्यतरजनकत्वम् इति फलम् अत्र सिद्धान्ते अभिमतमस्ति। अत्र एवं भाष्यं वर्तते। इष्टान् अभिप्रेतान् भोगान् हि वह युष्मभ्यं देवाः दास्यन्ते वितरिष्यन्ति। स्त्री पशुपुत्रादीन् यज्ञभाविताः यज्ञैः विधिताः तोषिताः इत्यर्थः। तैः देवान् दत्तान् भोगान् अप्रदाय अदत्वा आनरण्यम् अगृत्वा इति व्याख्यातम्। तत्र एवं आनन्दगिर्याचार्यैः उक्तं मुमुक्षुत्व बुभुक्षुत्व विभागेन श्रेयसि विकल्पः। यतोहि तत्र श्रेयः इति पदं द्विधा व्याख्यातं भाष्यकारैः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इत्यत्र श्रेयः इति शब्दस्य स्वर्गं वा परं श्रेयो वा अवाप्स्यथ इति द्विधा व्याख्यातं। तत्र आनन्दगिर्याचार्यैः मुमुक्षुत्व बुभुक्षुत्व विभागेन श्रेयसि विकल्पः। अनन्तरं निष्कर्षार्थोऽपि उक्तः देवानां ऋषीणां पितॄणां च यज्ञेन ब्रह्मचर्येण प्रजया च सन्तोषम् अनापाद्य स्वकीयं कार्यकरणसङ्घातमेव पोष्टुं भुञ्जानः तस्करो भवति इत्येवं निन्दा अपि कृता। तथा च एवं रीत्या अत्र अर्थः विव्रियते। तथा च देवता प्रसादः भविष्यति, देवतादीनां प्रसादः भविष्यति कर्म त्वं यदि अनुतिष्ठसि तेन च तव इष्टः भोगः लभ्यते इति अत्रापि कर्मणि प्रवर्तयति इत्येव वक्तव्यम्। अत्रापि कर्मयोगस्य कर्मयोगे न प्रवर्तयति किन्तु कर्मणि प्रवर्तयति इति वक्तव्यम् अनेनापि श्लोकेन। अनन्तरं यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात् इत्यनेन यः यज्ञार्थं यत्किञ्चित् अन्नं निर्माति अन्नादिकं तत्तत्कर्मणि यत् अङ्गत्वेन अनन्तरं तच्छिष्टं यः भुङ्क्ते सः सर्वकिल्बिषैः मुच्यते। इतरे तु ये स्वस्य कृते एव पाकं कुर्वन्ति भुञ्जते च ते तु पापं प्राप्नुवन्ति इत्येवं श्लोकः वर्तते। परन्तु अत्रापि ये पचन्ति आत्मकारणात् इत्यनेन वस्तुतस्तु अत्र निन्दा न विवक्षिता। यतोहि अत्र न हि निन्दान्यायः एव प्रवर्तनीयः अस्ति। यतोहि अत्रापि आनन्दगिर्याचार्यैः उक्तं ये तु आत्मंभरयः भाष्यमेवं वर्तते। ये तु आत्मंभरयः भुञ्जते ते त्वघं पापं स्वयमपि पापाः ये पचन्ति पाकं निर्वर्तयन्ति आत्मकारणात् आत्महेतोः इति वाक्यं वर्तते। एवं परन्तु एवकारस्तु तथा वक्तुं शक्यते। एवकारस्तु प्रकृते नास्ति। तर्हि इत्येवकारस्तु नास्ति। तर्हि अत्र आनन्दगिर्याचार्यैः किमुक्तं महायज्ञानुष्ठानस्तुत्यर्थं तदनुष्ठानविमुखान् निन्दति इति आनन्दगिर्याचार्यैः उक्तं। तेन किं ज्ञायते? न हि निन्दान्यायः वर्तते। एवं न तर्हि इत्युक्ते यः स्वस्य बुभुक्षानिवृत्त्यर्थं किञ्चित् पङ्क्त्वा भुङ्क्ते तस्य पापं तु न भविष्यति। परन्तु एवं एवं इत्युक्ते आत्मतृप्त्यर्थमेव यः भुङ्क्ते तस्य तु निन्दा इति वक्तुं शक्यते। परन्तु एवकारः नास्ति इति कृत्वा व्याख्याकारैः न हि निन्दान्यायेन तद् योजितम् इति वक्तव्यं। तथा च सति यदि निन्दा नास्ति परन्तु अर्थात् यः स्वस्य कृते एव पाकं करोति तस्य तु निन्दा अस्ति इति सूच्यते इति तु वक्तुं शक्यते इति स्थितिः। तथा च तात्पर्यं कुत्र वक्तव्यं? तात्पर्यं तु अत्र वक्तव्यं यज्ञशिष्टाशनं पापनिवर्तकम्। एवमेवं तर्हि तस्यापि इदानीं योगबुद्ध्या पापनिवर्तकत्वे तात्पर्यम् इति प्रकृते वक्तुं शक्यते। एवम् इत्युक्ते यज्ञशिष्टाशनस्य पापनिवर्तकत्वम् अनेन श्लोकेन उच्यते इत्युक्ते इदानीं प्रकरणेन अन्वयः भवति अस्य श्लोकस्य। अनन्तरम् अन्नाद् भवन्ति भूतानि पर्जन्याद् अन्नसम्भवः यज्ञाद् भवति पर्जन्यः यज्ञः कर्मसमुद्भवः इति अस्ति। अत्रापि अन्नाद् भवन्ति भूतानि स्पष्टं, पर्जन्याद् अन्नसम्भवः यज्ञाद् भवति पर्जन्यः इत्यत्र अत्र यज्ञशब्दस्य अपूर्वम् इति अर्थः व्याख्यातः। पूर्वं तु यज्ञशब्दस्य विष्णुः इति अर्थः व्याख्यातः, अत्र तु अपूर्वम् इति। एवं वर्तते। केवलं
यज्ञात् भवति पर्जन्यः अग्नौ प्रास्ता आहुतिः सम्यक् आदित्यम् उपतिष्ठते आदित्या जायते वृष्टिः वृष्टेरन्नं ततः प्रजाः इति स्मृतेः यज्ञः अपूर्वम् इति भाष्यं केवलं भाष्यं स्मारयितुं यज्ञः अपूर्वम् इति भाष्ये वर्तते ततः यज्ञशब्दस्य अपूर्वं यतोहि यज्ञः कर्मसमुद्भवः इति वाक्यशेषः अस्ति तदनुसारेण अत्र एवमर्थः स्वीकृतः अस्ति अनन्तरं तथा च यज्ञात् भवति पर्जन्यः यज्ञः कर्मसमुद्भवः तथा च किमुक्तं कर्मणि एवं तदपि अग्रिमश्लोकः परन्तु अस्मिन् श्लोके किमुच्यते इत्युक्ते कर्मणः अपूर्वहेतुत्वं वर्तते इदञ्च अपूर्वं जगत्प्रवृत्तिं वृत्ति इत्युक्ते तव अग्रे सुकृतं समीचीनं फलं दास्यति इति कृत्वापि त्वं कर्म कुरु इति कर्मणि प्रवर्तयति भगवान् अनन्तरं तु कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् इति वर्तते अत्र ब्रह्मशब्दस्य वेदः इति अर्थः व्याख्यातः ब्रह्मोद्भवं विद्धि ब्रह्म अक्षरसमुद्भवं वेदस्तु अक्षरसमुद्भवम् अक्षरशब्दस्य परमात्मा इत्यर्थः तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् अतः तस्मात् सर्वगतं सर्वार्थप्रकाशकं ब्रह्म वेदः यज्ञे नित्यं प्रतिष्ठितम् इत्यनेन नित्यं प्रतिष्ठितम् इति नित्यत्वविशेषणेन अत्र अपौरुषेयत्वं वेदस्य बोध्यते गुरुचरणैः टिप्पण्याम् अपि तत्र अनेन अपौरुषेयत्वं बोध्यते इति व्याख्यातं तथा च अत्र किं प्रतिपाद्यते इत्युक्ते अपौरुषे वेद प्रतिपाद्यत्वं कर्मणः वर्तते तस्मात् त्वं कर्म कुरु इति पुनः कर्मणि प्रवृत्त्यर्थं हेत्वन्तरम् अत्र समुच्चीयते अनन्तरम् एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति इत्यनेन पुनः अघायुः भविष्यति इत्यादि निन्दा श्रूयते इति कृत्वा अत्रापि विहितकर्मानुष्ठाने सति प्रत्यवायः उच्यते तस्मादपि त्वम् अवश्यं कर्म कुरु अन्यथा जगच्चक्रमेव तव सम्यक् न स्यात् तस्मात् त्वम् अवश्यं प्रवृत्तिं कुरु इति षोडशश्लोकपर्यन्तम् अर्थः उक्तः तथा च इदानीं यथा भाष्यं पूर्वं मया उक्तम् एतावत्पर्यन्तं प्रवृत्त्यर्थं कारणानि उक्तानि अकरणे दोषसङ्कीर्तनं च कृतम् इति भाष्यवाक्यं वर्तते तथा च किञ्चित् गणयामश्चेत् कति कारणानि उक्तानि इति किञ्चित् गणयितुं शक्यते तत्र आदौ तु ज्ञानयोगकारणत्वम् अनन्तरम् अज्ञस्य सर्वदा गुणैः विचाल्यमानत्वं विहितकर्मानुष्ठानस्य सदाचारत्वं स्तुतिः क्रियते स्तुतिः कृता अनन्तरश्लोके अनन्तरं विहितकर्मानुष्ठानस्य शरीरयात्रा निर्वाहकत्वम् अन्यथा शरीरयात्रापि न प्रसिद्ध्येत कर्मणः इत्यत्र अनन्तरं कर्मयोगस्य बन्धकत्वाभावः अनन्तरं विहितकर्मानुष्ठानस्य अभिप्रेतफलविशेषजनकत्वम् अनन्तरं विहितकर्मानुष्ठानस्य देवताप्रसादद्वारा मोक्षस्वर्गान्यतरजनकत्वमस्ति यथा भाष्ये द्विधा व्याख्यातम् इति उक्तं मया श्रेयः इति पदस्य द्विधा व्याख्यानं कृतं तदनुसारेण इदमुक्तम् अनन्तरं कर्मानुष्ठानजन्यस्य देवताप्रसादस्य इष्टभोगप्रापकत्वं देवता इति पदं पुनः ऋषि पितृ एतत् उभयोः अपि उपलक्षणम् इति वक्तव्यं व्याख्यानुसारेण अनन्तरं यज्ञशिष्टाशनस्य पापनिवर्तकत्वं यदि न हि निन्दान्यायेन इति उच्यते अन्यथा तु वस्तुतः निन्दा इत्येव वक्तुं शक्यते यथा शास्त्रिपादैः उक्तं तथापि सूचयितुं शक्यते अनन्तरं कर्मणः अपूर्वहेतुत्वेन जगच्चक्रप्रवृत्तिहेतुत्वं यज्ञार्थात् कर्मणोऽन्यत्र अनन्तरं कर्मणः अपौरुषेयवेदप्रतिपादितत्वम् इत्येवम् 11 कारणानि भगवता उक्तानि अर्जुनस्य प्रवृत्त्यर्थम् इति अवगन्तुं शक्यते दोषस्तु प्रत्यवायरूपः अनन्तरं स्तेनत्वरूपः अपि तत्प्रयुक्तः दोषः अपि भविष्यति इति उक्तं तर्हि एतादृशदोषसङ्कीर्तनं च कृतम् इति षोडशश्लोकपर्यन्तम् एवं व्याख्यातुं शक्यते तदुत्तरं किं कृतं तत्र आत्मविद्भिरपि साङ्ख्यैः इदं कर्म कर्तव्यं वा इदानीम् अर्जुनस्य सन्देहः जातः तर्हि सम्यक् दर्शनवतः कर्तव्यं नास्ति इति उक्तम् अनन्तरं भगवता तदुत्तरश्लोकः अस्ति यस्तु अस्तु पञ्चनिमेषेषु अस्तु तर्हि अनन्तरं अनन्तरं केचन निमेषद्वये इत्युक्ते अनन्तरं निमेषद्वये अनन्तरं लोकसङ्ग्रहार्थम् 8 श्लोकाः वर्तन्ते इत्युक्ते लोकसङ्ग्रहार्थं त्वं कर्म कुरु इत्येतद् उपदिष्टम् इत्युक्ते अहं यथा लोकसङ्ग्रहार्थं कर्म करोमि अहं भगवान् तथा त्वमपि कुरु इति लोकसङ्ग्रहश्च उन्मार्गप्रवृत्तिवारणम् इति व्याख्यातं भाष्यकारैः उन्मार्गप्रवृत्ति मधुसूदन्यं तत्रैव स्वधर्मे प्रवृत्ति
करणम् उन्मार्गप्रवृत्तिवारणं च इति स्वस्वधर्मे प्रवृत्ति कारणं इत्युक्ते प्रवर्तकत्वम् इति एकम् इतोपि एकं दलं निवेशितं भाष्यकारैः तु केवलम् उन्मार्गप्रवृत्तिनिवारणम् इत्येव उक्तम् इति लोकसङ्ग्रहलक्षणे अनन्तरम् 8 श्लोकाः लोकसङ्ग्रहार्थम् उक्ताः तदुत्तरं श्लोकद्वयम् अनन्तरम् अन्ये श्लोकाः सर्वेपि कामस्य वैरित्यप्रदर्शनार्थम् अनेके श्लोकाः उक्ताः इति एतावत्पर्यन्तं संक्षेपेण अत्र उपसंह्रियते समयः गीतार्थसङ्ग्रहे तृतीय अध्याय अर्थश्च इत्थं सङ्गृहीतः सर्वेश्वरेव असक्त्या लोकरक्षायै गुणेष्वारोप्य कर्तृतां सर्वेश्वरेवान्यस्योक्ता तृतीये कर्म कार्यता इति उच्यते।